श्रीगणपते स्तोत्रम्। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्बलिं वधनता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरा पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात् सदा नागाननः विघ्नाटवी हव्यवाड विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पंचाननः विघ्नोत्तुंगगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोगघन प्रचंड पवनो विघ्नेश्वरः पातु नः। खरवं स्थूलतनुं गजेन्द्रवदनं लंबोदरं सुंदरं प्रश्यन्दनमदगन्धलुब्धमधुव्यालोलगण्डस्थलं दन्ताघातविदारिताररुधिरेः सिन्धूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं। गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगितदृशे नमः। अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जा भयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। विघ्नेश वीर्याणि विचित्रकाणि वन्दीजनैर्मागधकै स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व। गणेशहेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः। अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः। अनन्तचिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभासि अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कहस्तवनेन नौतिः
अतः प्रणामेन सुसिद्धिदोस्तु तमेकदं तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहम्। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। श्रीऋणहर्ता गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवशे परमेशान सर्वाशास्त्रार्थपारग उपायं मृणनाशस्य कृपया वद साम्प्रतम्। शिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरकर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहरकर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गों कीलकं मम सकलऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धे सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कान्तिसिद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। इदं तृणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः अस्यैवायुतसङ्ख्या विपुरश्चरणमीरितं सहस्रावर्तनात् सद्यो वाञ्छितं लभते फलम्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीषोडशी शतनामस्तोत्रम्। भृगुवाच चतुर्वक्त्रजगन्नाथ स्तोत्रं वदमयि प्रभो यस्यानुष्ठानमात्रेण नरो भक्तिमवाप्नुयात्। ब्रह्मोवाच सहस्रनाम्नामाकृष्य नाम्नामष्टोत्तरं शतं गुह्याद् गुह्यतरं गुह्यं सुन्दर्यः प्रकीर्तितम्। अस्य श्रीषोडशष्टोत्तरशतनामस्तोत्रस्य शम्भुर्ऋषिः अनुष्टुप् छन्दः। श्रीषोडशी देवता धर्मार्थकाममोक्षसिद्ध्यर्थे विनियोगः। ॐ त्रिपुरा षोडशी माता त्र्यक्षरा त्रितयात्रयी सुन्दरी सुमुखी सेव्या सामवेदपरायणा शारदा शब्दनिलया सागरा सरिदम्बरा शुद्धा शुद्धतनुस्साध्वी शिवध्यानपरायणा स्वामिनी शम्भुवनिता शाम्भवी च सरस्वती समुद्रमथिनी शीघ्रगामिनी शीघ्रसिद्धिदा
साधु सेव्या साधु गम्या साधु संतुष्टमानसा खट्वांगधारिणी खरवा खड्ग खरपधारिणी षड्वर्ग भावरहिता षड्वर्ग परिचारिका षड्वर्गा च षडंगा च षोढा षोडश वार्षिकी क्रतुरूपा क्रतुमगी ऋभुक्ष क्रतुमंडिता कवर्गादि पवर्गान्ता अनंतस्थानंतरूपिणी आकाराकार रहिता काल मृत्यु जरापहा त्वन्वी तत्त्वश्वरी रतारा त्रिवर्षा ज्ञान रूपिणी काली कराली कामेशी छाया संज्ञाप्यरुन्धति निर्विकल्पा महावेगा महोत्साहा महोदरी मेघा बलाका विमला विमल ज्ञानदायिनी गौरी वसुंधरा गोप्त्री गवां पति निषेविता भगांगा भगरूपा च भक्तिभावपरायणा छिन्नमस्ता महाधूमा तथा धूम्र विभूषणा धर्मकर्मादिरहिता धर्मकर्मपरायणा सीता मातंगिनी मेधा मधुदैत्य विनाशिनी भैरवी भुवना माता भगदा भवसुंदरी भावुका बगलाकृत्या बाला त्रिपुर सुंदरी रोहिणी रेवती रम्या रंभा रावण वंदिता शतयज्ञमयी सत्वा शतक्रतो वरप्रदा शतचंद्रानना देवी सहस्रादित्य सन्निभा सोम सूर्याग्निनयना व्याघ्रचरमांबरावृता अर्धेन्दुधारिणी मत्ता मदिरा मदिरेक्षणा इति ते कथितं गोप्यं नाम्नामष्टोत्तरं शतं सुन्दर्याः सर्वदं सेव्यं महापातकनाशनं गोपनीयं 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 कलौ युगे सहस्रनाम पाठस्य फलं यद्वै प्रकीर्तितं तस्मात् कोटिगुणं पुण्यं स्तवस्यास्य प्रकीर्तनात् पठेत् सदा भक्तियुतो नरो यो निषेधकालेऽप्यरुणोदये वा प्रदोषकाले नवमी दिनेऽथवा लभेत् भोगान् परमाद्भुतान् प्रियान् जेतुं यस्त्रिपुरं हरेण हरिणा व्याजात् बलिं वधनता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरा पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात् सदा नागाननः विघ्नाटवी हव्यवाड विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पंचाननः विघ्नोत्तुंगगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोगघन प्रचंड पवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लंबोदरं सुंदरं प्रश्यन्दनमदगन्धलुब्धमधुव्यालोलगण्डस्थलं दन्ताघातविदारिताररुधिरे सिन्धूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगितदृशे नमः अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया यं ब्रह्मवेदान्तविदो वदन्ति
परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेशहेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेकविघ्नान्तकवक्रतुण्ड स्वसङ्गवासिश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभासि अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कहस्तवनेन नौतिः अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। श्रीऋणहर्ता गणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवशे परमेशान सर्वाशास्त्रार्थपारग उपायं मृणनाशस्य कृपया वद साम्प्रतं। शिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरकर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः श्रीऋणहरकर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गों कीलकं मम सकलऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः
सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धे, सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कांति सिद्ध्यर्थं पूजितो गणनायकः, सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः, सदैव पार्वती पुत्र ऋणनाशं करोतु मे। इदं तृणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्, एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः, अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं। सहस्रावर्तनात् सद्यो वाञ्छितं लभते फलम्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीषोडशी शतनामस्तोत्रम्। भृगुवाच चतुर्वक्त्र जगन्नाथ स्तोत्रम् वद मयि प्रभो, यस्यानुष्ठानमात्रेण नरो भक्तिमवाप्नुयात्। ब्रह्मोवाच सहस्रनाम्नामाकृष्य नाम्नामष्टोत्तरं शतम्, गुह्याद् गुह्यतरं गुह्यं सुन्दर्यः प्रकीर्तितम्। अस्य श्रीषोडशष्टोत्तरशतनामस्तोत्रस्य शम्भुर्ऋषिः अनुष्टुप्-छन्दः। श्रीषोडशी देवता धर्मार्थकाममोक्षसिद्ध्यर्थे विनियोगः। ॐ त्रिपुरा षोडशी माता त्र्यक्षरा त्रितयात्रयी, सुन्दरी सुमुखी सेव्या सामवेदपरायणा। शारदा शब्दनिलया सागरा सरिदम्बरा, शुद्धा शुद्धतनुस्साध्वी शिवध्यानपरायणा। स्वामिनी शम्भुवनिता शाम्भवी च सरस्वती, समुद्रमथिनी शीघ्रगामिनी शीघ्रसिद्धिदा। साधुसेव्या साधुगम्या साधुसन्तुष्टमानसा, खट्वाङ्गधारिणी खरवा खड्गस्खर्पधारिणी। षड्वर्गभावरहिता षड्वर्गपरिचारिका, षड्वर्गा च षडङ्गा च षोडा षोडशवार्षिकी। क्रतुरूपा क्रतुमगी ऋभुक्षक्रतुमण्डिता, कवर्गादि पवर्गान्ता अनन्तस्थानन्तरूपिणी। आकाराकाररहिता कालमृत्युजरापहा, त्वन्वी तत्त्वश्वरी रतारा त्रिवर्षा ज्ञानरूपिणी। काली कराली कामेशी छाया संज्ञाप्यरुन्धती, निर्विकल्पा महावेगा महोत्साहा महोदरी। मेघा बलाका विमला विमल ज्ञानदायिनी, गौरी वसुन्धरा गोप्त्री गवां पतिनिषेविता। भगांगा भगरूपा च भक्तिभावपरायणा, छिन्नमस्ता महाधूमा तथा धूम्रविभूषणा। धर्मकर्मादिरहिता धर्मकर्मपरायणा, सीता मातंगिनी मेधा मधुदैत्यविनाशिनी। भैरवी भुवना माता भगदा भवसुन्दरी, भावुका बगलाकृत्या बाला त्रिपुरसुन्दरी। रोहिणी रेवती रम्या रम्भा रावणवन्दिता, शतयज्ञमयी सत्त्वा शतक्रतुवरप्रदा। शतचन्द्रानना देवी सहस्रादित्यसन्निभा, सोमसूर्याग्निनयना व्याघ्रचरमाम्बरावृता। अर्धेन्दुधारिणी मत्ता मदिरा मदिरेक्षणा, इति ते कथितं गोप्यं नाम्नामष्टोत्तरं शतम्। सुन्दर्याः सर्वदं सेव्यं महापातकनाशनं, गोपनीयं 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 कलौ युगे। सहस्रनाम पाठस्य फलं यद्वै प्रकीर्तितं, तस्मात् कोटिगुणं पुण्यं स्तवस्यास्य प्रकीर्तनात्। पठेत् सदा भक्तियुतो नरो यो, निषेधकालेऽप्यरुणोदये वा। प्रदोषकाले नवमी दिनेऽथवा, लभेत् भोगान् परमाद्भुतान् प्रियान्। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद् बलिं वधनता, स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरा। पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये,
ध्यातः पंचशरेण विश्वजितये पायात् सदा नागाननः विघ्नद्वान्तनिवारणैकतरणिर्विघ्नाटवीहव्यवाड् विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पंचाननः विघ्नोत्तुङ्गगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोगघन प्रचण्ड पवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रश्यन्दनमदगन्धलुब्धमधुव्यालोलगण्डस्थलम् दन्ताघातविदारिताररुधिरेः सिन्धूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगितदृशे नमः अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थम् दोर्भिः पाशाङ्कुशाब्जा भयवरमनसं चन्द्रमौलिं त्रिनेत्रम् ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दीजनैर्मागधकै स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेशहेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभासि अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कहस्तवनेन नौतिः अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहम्
यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। श्रीऋणहर्ता गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवशे परमेशान सर्वाशास्त्रार्थपारग उपायं मृणनाशस्य कृपया वद साम्प्रतम्। शिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरकर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहरकर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गों कीलकं मम सकलऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धे सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कान्तिसिद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। इदं तृणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः अस्यैवायुतसङ्ख्या विपुरश्चरणमीरितं सहस्रावर्तनात् सद्यो वाञ्छितं लभते फलम्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीषोडशी शतनामस्तोत्रम्। भृगुवाच चतुर्वक्त्रजगन्नाथ स्तोत्रं वदमयि प्रभो यस्यानुष्ठानमात्रेण नरो भक्तिमवाप्नुयात्। ब्रह्मोवाच सहस्रनाम्नामाकृष्य नाम्नामष्टोत्तरं शतं गुह्याद् गुह्यतरं गुह्यं सुन्दर्यः प्रकीर्तितम्। अस्य श्रीषोडशष्टोत्तरशतनामस्तोत्रस्य शम्भुर्ऋषिः अनुष्टुप् छन्दः। श्रीषोडशी देवता धर्मार्थकाममोक्षसिद्ध्यर्थे विनियोगः। ॐ त्रिपुरा षोडशी माता त्र्यक्षरा त्रितयात्रयी सुन्दरी सुमुखी सेव्या सामवेदपरायणा शारदा शब्दनिलया सागरा सरिदम्बरा शुद्धा शुद्धतनुस्साध्वी शिवध्यानपरायणा स्वामिनी शम्भुवनिता शाम्भवी च सरस्वती समुद्रमथिनी शीघ्रगामिनी शीघ्रसिद्धिदा साधुसेव्या साधुगम्या साधुसन्तुष्टमानसा खट्वाङ्गधारिणी खरवा खड्गस्खर्पधारिणी षड्वर्गभावरहिता षड्वर्गपरिचारिका षड्वर्गा च षडङ्गा च षोडा षोडशवार्षिकी क्रतुरूपा क्रतुमगी ऋभुक्ष क्रतुमण्डिता कवर्गादि पवर्गान्ता
अनन्तस्थानन्तरूपिणी आकाराकाररहिता कालमृत्युजरापहा त्वन्वी तत्त्वश्वरीरतारा त्रिवर्षा ज्ञानरूपिणी काली करालिकामेशी छाया संज्ञाप्यरुन्धती निर्विकल्पा महावेगा महोत्साहा महोदरी मेघा बलाका विमला विमल ज्ञानदायिनी गौरी वसुंधरा गोप्त्री गवांपति निषेविता भगांगा भगरूपा च भक्तिभावपरायणा छिन्नमस्ता महाधूमा तथा धूम्रविभूषणा धर्मकर्मादिरहिता धर्मकर्मपरायणा सीता मातंगिनी मेधा मधुदैत्य विनाशिनी भैरवी भुवना माता भयदा भवसुंदरी भावुका बगलाकृत्या बाला त्रिपुरसुंदरी रोहिणी रेवती रम्या रंभा रावणवंदिता शतयज्ञमयी सत्त्वा शतक्रतो वरप्रदा शतचंद्रानना देवी सहस्रादित्य सन्निभा सोम सूर्याग्निनयना व्याघ्रचरमांबरावृता अर्धेन्दुधारिणी मत्ता मदिरा मदिरेक्षणा इति ते कथितं गोप्यं नाम्नामष्टोत्तरं शतं सुन्दर्याः सर्वदं सेव्यं महापातकनाशनं गोपनीयं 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 कलौ युगे सहस्रनाम पाठस्य फलं यद्वै प्रकीर्तितं तस्मात् कोटिगुणं पुण्यं स्तवस्यास्य प्रकीर्तनात् पठेत् सदा भक्तियुतो नरो यो निषेधकालेऽप्यरुणोदये वा प्रदोषकाले नवमी दिनेऽथवा लभेत् भोगान् परमाद्भुतान् प्रियान् जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद् बलिं वधनता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरा पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात् सदा नागाननः विघ्नाटवी हव्यवाड विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पंचाननः विघ्नोत्तुंगगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोगघन प्रचंड पवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लंबोदरं सुंदरं प्रश्यन्दनमदगन्धलुब्धमधुव्यालोलगण्डस्थलं दन्ताघातविदारिताररुधिरे सिन्धूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगितदृशे नमः अगजानन पदमार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दीजनैर्मागधकै स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व
गणेश हेरंब गजाननेति महोदर स्वानुभव प्रकाशिन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदंत एवं त्यजत प्रभीति अनेक विघ्नांतक वक्रतुंड स्वसंगवासिश्च चतुर्भुजेति कवीश देवांतक नाशकारिन् वदंत एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेश ह्यभेद भेदादि विहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभासि अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कहस्तवनेन नौतिः अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। श्रीऋणहर्ता गणेशस्तोत्रम् कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवशे परमेशान सर्वाशास्त्रार्थपारग उपायं मृणनाशस्य कृपया वद साम्प्रतं। शिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ओम अस्य श्रीऋणहरकर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुभ छन्दः श्रीऋणहरकर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गों कीलकं मम सकलऋणनाशने जपे विनियोगः। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशस्तु पूजितश्च विसिद्धे सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कान्तिसिद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे।
इदं तृणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सद्यो वाञ्छितं लभते फलम् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीषोडशी शतनामस्तोत्रम्। भृगुवाच चतुर्वक्त्र जगन्नाथ स्तोत्रम् वदमयि प्रभो यस्यानुष्ठानमात्रेण नरो भक्तिमवाप्नुयात्। ब्रह्मोवाच सहस्रनाम्नामाकृष्य नाम्नामष्टोत्तरं शतम् गुह्याद् गुह्यतरं गुह्यं सुन्दर्यः प्रकीर्तितम्। अस्य श्रीषोडशष्टोत्तरशतनामस्तोत्रस्य शम्भुर्ऋषिः अनुष्टुप्छन्दः श्रीषोडशी देवता धर्मार्थकाममोक्षसिद्ध्यर्थे विनियोगः। ॐ त्रिपुरा षोडशी माता त्र्यक्षरा त्रितयात्रयी सुन्दरी सुमुखी सेव्या सामवेदपरायणा शारदा शब्दनिलया सागरा सरिदम्बरा शुद्धा शुद्धतनुस्साध्वी शिवध्यानपरायणा स्वामिनी शम्भुवनिता शाम्भवी च सरस्वती समुद्रमथिनी शीघ्रगामिनी शीघ्रसिद्धिदा साधुसेव्या साधुगम्या साधुसन्तुष्टमानसा खट्वाङ्गधारिणी खरवा खड्गस्खर्पधारिणी षड्वर्गभावरहिता षड्वर्गपरिचारिका षड्वर्गा च षडङ्गा च षोढा षोडशवार्षिकी क्रतुरूपा क्रतुमगी ऋभुक्षक्रतुमण्डिता कवर्गादि पवर्गान्ता अनन्तस्थानन्तरूपिणी आकाराकाररहिता कालमृत्युजरापहा त्वन्वी तत्त्वश्वरी रतारा त्रिवर्षा ज्ञानरूपिणी काली कराली कामेशी छाया संज्ञाप्यरुन्धती निर्विकल्पा महावेगा महोत्साहा महोदरी मेघा बलाका विमला विमल ज्ञानदायिनी गौरी वसुन्धरा गोप्त्री गवां पतिनिषेविता भगांगा भगरूपा च भक्तिभावपरायणा छिन्नमस्ता महाधूमा तथा धूम्रविभूषणा धर्मकर्मादिरहिता धर्मकर्मपरायणा सीता मातंगिनी मेधा मधुदैत्यविनाशिनी भैरवी भुवना माता भगदा भवसुन्दरी भावुका बगलाकृत्या बाला त्रिपुरसुन्दरी रोहिणी रेवती रम्या रम्भा रावणवन्दिता शतयज्ञमयी सत्त्वा शतक्रतुवरप्रदा शतचन्द्रानना देवी सहस्रादित्यसन्निभा सोमसूर्याग्निनयना व्याघ्रचरमाम्बरावृता अर्धेन्दुधारिणी मत्ता मदिरा मदिरेक्षणा इति ते कथितं गोप्यं नाम्नामष्टोत्तरं शतम् सुन्दर्याः सर्वदं सेव्यं महापातकनाशनं गोपनीयं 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 कलौ युगे सहस्रनाम पाठस्य फलं यद्वै प्रकीर्तितं तस्मात् कोटिगुणं पुण्यं स्तवस्यास्य प्रकीर्तनात् पठेत् सदा भक्तियुतो नरो यो निषेधकालेऽप्यरुणोदये वा प्रदोषकाले नवमी दिनेऽथवा लभेत् भोगान् परमाद्भुतान् प्रियान्।